नमो नमः। द्वादश कक्षायाः ऋतिका इति संस्कृत पाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं पञ्चम पाठस्य तृतीयं भागं पठिष्यामः। पाठस्य नाम अस्ति अहो राजते कीदृशीयं हिमानी इति। अधुना अनुपमः शिक्षिकां किं पृच्छति इति पश्यामः। अनुपमः मान्ये दीर्घदीर्घाणि एतानि स्थानानि किं मठाः सन्ति। अधुना शब्दार्थान् पश्यामः। अनुपमः इत्यत्र अनुपम इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। कश्चन बालकः इत्यर्थः। मान्ये इत्यत्र मान्य इति आकारान्तस्य स्त्रीलिङ्गशब्दस्य सम्बोधने प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। शिक्षिके इत्यर्थः। दीर्घदीर्घाणि इत्यत्र दीर्घदीर्घ इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। एतानि इत्यत्र एतद् इति दकारान्तस्य सर्वनामशब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। इमानि इत्यर्थः। स्थानानि इत्यत्र स्थान इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। स्थलानि इत्यर्थः। किम् अव्ययत्वेन प्रयोगः। मठाः इत्यत्र मठ इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। आश्रमाः इत्यर्थः। सन्ति इत्यत्र अस् धातुः लट् लकारस्य प्रथमपुरुषस्य बहुवचनान्तं रूपम् अस्ति। वर्तन्ते इत्यर्थः। इदानीम् अवबोधनं कुर्मः। सन्ति अर्थात् वर्तन्ते इति। वाक्ये मान्ये इति सम्बोधनपदं कस्य प्रयुक्तम् अस्ति। वाक्ये मान्ये इति सम्बोधनपदं शिक्षिकायै प्रयुक्तम् अस्ति। अत्र एतानि इति सर्वनामविशेषणपदस्य विशेष्यं पदं किम् अस्ति। अत्र एतानि इति सर्वनामविशेषणपदस्य विशेष्यं पदं स्थानानि इति अस्ति। एतानि स्थानानि कीदृशानि सन्ति। एतानि स्थानानि दीर्घदीर्घाणि सन्ति। दीर्घदीर्घाणि एतानि स्थानानि किं मठाः सन्ति इति कः कं पृच्छति। दीर्घदीर्घाणि एतानि स्थानानि किं मठाः सन्ति इति अनुपमः शिक्षिकां पृच्छति। तदा शिक्षिका किं वदति इति अधुना पश्यामः। शिक्षिका समीचीनम् उक्तम्। सिन्धुनद्याः पूर्वतः लेहनगरस्य दक्षिणपूर्वभागे शे थिक्षे हेमिस् स्ताक्ना माठो नामानः एते प्रख्याता बौद्धमठाः सन्ति। अधुना शब्दार्थान् पश्यामः। समीचीनम् इति अव्ययपदम्। सम्यक् इत्यर्थः। उक्तम् इत्यत्र वच् धातोः तप्रत्ययान्तस्य रूपम् अस्ति। उक्त इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। कथितम् इत्यर्थः। सिन्धुनद्याः इत्यत्र सिन्धुनदी इति ईकारान्तस्य स्त्रीलिङ्गशब्दस्य षष्ठी विभक्तौ एकवचनान्तं रूपम् अस्ति। पूर्वतः इत्यत्र पूर्वशब्दः तसिल् प्रत्ययः च वर्तते। एतत् अव्ययपदम् अस्ति। पूर्वभागे इत्यर्थः। लेहनगरस्य इत्यत्र लेहनगर इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य षष्ठी विभक्तौ एकवचनान्तं रूपम् अस्ति। लेहनामकस्थानस्य इत्यर्थः। दक्षिणपूर्वभागे इत्यत्र दक्षिणं च पूर्वं च इति दक्षिणपूर्वं तस्य भागः दक्षिणपूर्वभागः तस्मिन् इति विग्रहः। दक्षिणपूर्वभाग इति अकारान्त पुंलिङ्गशब्दः
सप्तमी विभक्तिः एकवचनम् अस्ति नैरृत्यभागे अथवा दक्षिणपूर्वदिशायाम् इत्यर्थः शे थिक्षे हेमिस् स्ताक्ना माठो नामानः इत्यत्र नामन इति नकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति शे थिक्षे हेमिस् स्ताक्ना माठो स्थानानां नामानि सन्ति एते इत्यत्र एतत् इति दकारान्तस्य सर्वनाम पुंलिङ्गशब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति इमे इत्यर्थः प्रख्याताः इत्यत्र प्र उपसर्गः ख्या धातुः क्त प्रत्ययः च अस्ति प्रख्यात इति अकारान्त पुंलिङ्ग शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति प्रसिद्धाः इत्यर्थः बौद्ध मठाः इत्यत्र बौद्ध मठ इति अकारान्त पुंलिङ्ग शब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति बौद्ध आश्रमाः इति भावः सन्ति इत्यत्र अस् धातुः लट् लकारः प्रथमपुरुषः बहुवचनं च अस्ति वर्तन्ते इत्यर्थः इदानीं वाक्यस्य अवबोधनं पश्यामः सन्ति अर्थात् वर्तन्ते के वर्तन्ते बौद्धमठाः वर्तन्ते कीदृशाः बौद्धमठाः वर्तन्ते प्रसिद्धाः बौद्धमठाः वर्तन्ते वाक्ये एते इति सर्वनामपदं कस्य कृते प्रयुक्तम् अस्ति वाक्ये एते इति सर्वनामपदं बौद्धमठानां कृते प्रयुक्तम् अस्ति के प्रसिद्धाः बौद्धमठाः वर्तन्ते शे थिक्षे हेमिस् स्ताक्ना माठो एते प्रसिद्धाः बौद्धमठाः वर्तन्ते शे थिक्षे हेमिस् स्ताक्ना माठो एते प्रसिद्धाः बौद्धमठाः कुत्र वर्तन्ते शे थिक्षे हेमिस् स्ताक्ना माठो एते प्रसिद्धाः बौद्धमठाः दक्षिणपूर्वभागे वर्तन्ते कस्य दक्षिणपूर्वभागे शे थिक्षे हेमिस् स्ताक्ना माठो एते प्रसिद्धाः बौद्धमठाः वर्तन्ते लेहनगरस्य दक्षिणपूर्वभागे शे थिक्षे हेमिस् स्ताक्ना माठो एते प्रसिद्धाः बौद्धमठाः वर्तन्ते कुत्र लेहनगरस्य दक्षिणपूर्वभागे शे थिक्षे हेमिस् स्ताक्ना माठो एते प्रसिद्धाः बौद्धमठाः वर्तन्ते पूर्वतः लेहनगरस्य दक्षिणपूर्वभागे शे थिक्षे हेमिस् स्ताक्ना माठो एते प्रसिद्धाः बौद्धमठाः वर्तन्ते कस्याः पूर्वतः लेहनगरस्य दक्षिणपूर्वभागे शे थिक्षे हेमिस् स्ताक्ना माठो एते प्रसिद्धाः बौद्धमठाः वर्तन्ते सिन्धुनद्याः पूर्वतः लेहनगरस्य दक्षिणपूर्वभागे शे थिक्षे हेमिस् स्ताक्ना माठो एते प्रसिद्धाः बौद्धमठाः वर्तन्ते अग्रिमं वाक्यं पठामः स्टॉक पैलेस इत्याख्यः प्रासादोपि अत्रैव वर्तते अधुना शब्दार्थान् पश्यामः स्टॉक पैलेस इत्याख्यः इत्यत्र इति आख्यः इति विच्छेदः इत्याख्य इति अकारान्त पुंलिङ्ग शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति स्टॉक पैलेस इति नामकं स्थानम् इति प्रासादोपि अत्र प्रासादः अपि इति विच्छेदः प्रासादः इत्यत्र प्रासाद इति अकारान्तस्य पुंलिङ्ग शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति राजभवनम् इत्यर्थः प्रासादः अपि इत्यत्र सन्धिनियमेन विसर्गस्थाने ओ इति अभवत् अपि इति अव्ययपदम् अत्रैव इत्यत्र अत्र एव इति द्वे अव्ययपदे स्तः अत्र वृद्धिः सन्धिः अस्ति एतस्मिन् स्थाने इति भावार्थः वर्तते इत्यत्र वृत् इति आत्मनेपदी धातोः लट् लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति अस्ति इत्यर्थः इदानीं वाक्यस्य अवबोधनं पश्यामः वर्तते अर्थात् अस्ति किं वर्तते राजभवनं वर्तते
राजभवनस्य नाम किं वर्तते? राजभवनस्य नाम स्टॉक पैलेस वर्तते। स्टॉक पैलेस नामकं राजभवनं कुत्र वर्तते? स्टॉक पैलेस नामकं राजभवनं अत्रैव अर्थात लेह नगरे वर्तते। शिक्षिका शे, थिक्षे, हेमिस, स्टाकना, माठो, स्टॉक पैलेस इत्यादि बौद्ध मठान छात्रान चित्रे दर्शयति। अधुना अग्रिमं वाक्यं पठामः। अनामिका महोदये, बौद्ध मठेषु किं किं अवलोकितं भवत्या, ज्ञातुम् इच्छामः। अधुना शब्दार्थान् पश्यामः। अनामिका इत्यत्र अनामिका इति आकारान्त शब्दस्य स्त्रीलिंग शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। एका बालिका इत्यर्थः। महोदये इत्यत्र महोदया इति आकारान्तस्य स्त्रीलिंग शब्दस्य संबोधने प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। अत्र महोदये इति पदं शिक्षिकायै प्रयुक्तम्, अतः संबोधने महोदया इत्यस्य स्त्रीलिंग शब्दस्य महोदये इति भवति। बौद्धमठेषु इत्यत्र बौद्धमठ इति अकारान्तस्य पुंलिंग शब्दस्य सप्तमी विभक्तौ बहुवचनान्तं रूपम् अस्ति। बौद्धानां धार्मिकस्थानेषु इत्यर्थः। किम् किम् इत्यत्र किम् इति सर्वनाम शब्दस्य नपुंसकलिंग शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। अवलोकितम् इत्यत्र अव उपसर्गः लोक धातुः क्त प्रत्ययः च वर्तते। अवलोकित इति अकारान्तस्य नपुंसकलिंग शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। दृष्टम् इत्यर्थः। भवत्या इत्यत्र भवत् इति तकारान्तस्य सर्वनाम स्त्रीलिंग शब्दस्य तृतीया विभक्तौ एकवचनान्तं रूपम् अस्ति। अध्यापिका द्वारा इत्यर्थः। ज्ञातुम् इच्छामः इत्यत्र ज्ञातुम् इच्छामः इति विच्छेदः। ज्ञातुम् इत्यत्र ज्ञा धातोः तुमुन् प्रत्ययान्तस्य रूपम् अस्ति। ज्ञानं कर्तुम् इत्यर्थः। इच्छामः इत्यत्र इच्छ इति धातोः लट् लकारस्य उत्तमपुरुषस्य बहुवचनान्तं रूपम् अस्ति। वाञ्छामः इत्यर्थः। सम्प्रति अवबोधनं कुर्मः। के इच्छन्ति? छात्राः इच्छन्ति। छात्राः किम् इच्छन्ति? छात्राः ज्ञातुम् इच्छन्ति। छात्राः किं किं ज्ञातुम् इच्छन्ति? शिक्षिका बौद्धमठेषु यत् अवलोकनं कृतवती तत् सर्वं छात्राः ज्ञातुम् इच्छन्ति। अनामिका शिक्षिकां वदति यत् भवत्या बौद्धानां धार्मिकस्थानेषु यत् यत् दृष्टं तद् तद् वयम् अपि ज्ञातुम् इच्छामः इति। तदा शिक्षिका किं वदति इति अधुना पश्यामः। शिक्षिका मठानां विशालता भव्यता च प्रेक्षकान् प्रसभम् आकर्षतः। अधुना शब्दार्थान् पश्यामः। मठानाम् इत्यत्र मठ इति अकारान्तस्य पुंलिंग शब्दस्य षष्ठी विभक्तौ बहुवचनान्तं रूपम् अस्ति। आश्रमाणाम् इत्यर्थः। विशालता इत्यत्र विशालता इति आकारान्तस्य स्त्रीलिंग शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। बृहता इत्यर्थः। भव्यता इत्यत्र भव्यता इति आकारान्तस्य स्त्रीलिंग शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। दिव्यता इत्यर्थः। च इति अव्ययपदम्। प्रेक्षकान् इत्यत्र प्रेक्षक इति अकारान्तस्य पुंलिंग शब्दस्य द्वितीया विभक्तौ बहुवचनान्तं रूपम् अस्ति। दर्शकान् इत्यर्थः। प्रसभम् इति अव्ययपदम्। बलपूर्वकम् इत्यर्थः। आकर्षतः इत्यत्र आङ् उपसर्गः कृष् धातोः लट् लकारस्य प्रथमपुरुषस्य द्विवचनान्तं रूपम् अस्ति, अर्थात् मनांसि हरतः। अधुना वाक्यस्य अवबोधनं कुर्मः। कि आकर्षतः? विशालता भव्यता च आकर्षतः। विशालता भव्यता च कान् आकर्षतः? विशालता भव्यता च दर्शकान् आकर्षतः।
विशालता भव्यता च कथं दर्शकान् आकर्षतः। विशालता भव्यता च बलपूर्वकं दर्शकान् आकर्षतः। केषां विशालता भव्यता च बलपूर्वकं दर्शकान् आकर्षतः। मठानां विशालता भव्यता च बलपूर्वकं दर्शकान् आकर्षतः। अग्रिमं वाक्यं पठामः। भगवतो बुद्धस्य सप्तदशशताब्द्याः विशालकायामूर्तिः पुरातत्त्वसम्बन्धीनि चित्राणि पर्यटकानाम् आकर्षणकेन्द्रम्। अधुना शब्दार्थान् पश्यामः। भगवतः इत्यत्र भगवत् इति तकारान्तस्य पुंलिङ्गशब्दस्य षष्ठी विभक्तौ एकवचनान्तं रूपम् अस्ति। ईश्वरस्य इत्यर्थः। बुद्धस्य इत्यत्र बुद्ध इति अकारान्तस्य पुंलिङ्गशब्दस्य षष्ठी विभक्तिः एकवचनान्तं रूपम् अस्ति। महात्मनः बुद्धस्य इत्यर्थः। अत्र भगवतः इति पदं बुद्धस्य इत्यस्य पदस्य विशेषणम् अस्ति। बुद्धस्य इति पदं च विशेष्यपदम् अस्ति। सप्तदशशताब्द्याः इत्यत्र सप्तदशशताब्दी इति ईकारान्तस्य स्त्रीलिङ्गशब्दस्य षष्ठी विभक्तौ एकवचनान्तं रूपम् अस्ति। विशालकाया इत्यत्र विशालकाया इति आकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। दीर्घा उन्नता इत्यर्थः। मूर्तिः इत्यत्र मूर्ति इति इकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। प्रतिमा इत्यर्थः। अत्र विशालकाया इति पदं मूर्तिः इत्यस्य पदस्य विशेषणपदम् अस्ति। मूर्तिः च विशेष्यपदम् अस्ति। पुरातत्त्वसम्बन्धीनि इत्यत्र पुरातत्त्वसम्बन्धिन् इति नकारान्तनपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः बहुवचनम् अस्ति। प्राचीनवस्तुसम्बन्धीनि इत्यर्थः। चित्राणि इत्यत्र चित्र इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। छायारूपाणि इत्यर्थः। अत्र पुरातत्त्वसम्बन्धीनि इति पदं चित्राणि इत्यस्य पदस्य विशेषणपदम् अस्ति। चित्राणि च विशेष्यपदम् अस्ति। पर्यटकानाम् इत्यत्र पर्यटक इति अकारान्तस्य पुंलिङ्गशब्दस्य षष्ठी विभक्तौ बहुवचनान्तं रूपम् अस्ति। भ्रमणप्रियाणाम् इत्यर्थः। आकर्षणकेन्द्रम् आकर्षणस्य केन्द्रम् इति आकर्षणकेन्द्रम् इत्यत्र आकर्षणकेन्द्र इति अकारान्तनपुंसकलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। सम्मूहकस्थानम् इत्यर्थः। अधुना वाक्यस्य अवबोधनं कुर्मः। किम् अस्ति? आकर्षणकेन्द्रम् अस्ति। केषाम् आकर्षणकेन्द्रम् अस्ति? पर्यटकानाम् आकर्षणकेन्द्रम् अस्ति। कानि पर्यटकानाम् आकर्षणकेन्द्राणि सन्ति? चित्राणि पर्यटकानाम् आकर्षणकेन्द्राणि सन्ति। कीदृशानि चित्राणि पर्यटकानाम् आकर्षणकेन्द्राणि सन्ति? पुरातत्त्वसम्बन्धीनि चित्राणि पर्यटकानाम् आकर्षणकेन्द्राणि सन्ति। भगवतः बुद्धस्य कीदृशी मूर्तिः पर्यटकानाम् आकर्षणस्य केन्द्रम् अस्ति? भगवतः बुद्धस्य विशालकायामूर्तिः पर्यटकानाम् आकर्षणस्य केन्द्रम् अस्ति। कस्याः शताब्द्याः भगवतः बुद्धस्य विशालकायामूर्तिः पर्यटकानाम् आकर्षणस्य केन्द्रम् अस्ति? भगवतः बुद्धस्य सप्तदशशताब्द्याः विशालकायामूर्तिः पर्यटकानाम् आकर्षणस्य केन्द्रम् अस्ति। भगवतो बुद्धस्य सप्तदशशताब्द्याः विशालकाया मूर्तिः पुरातत्त्वसम्बन्धीनि चित्राणि पर्यटकानाम् आकर्षणकेन्द्रम् इति का वदति? भगवतो बुद्धस्य सप्तदशशताब्द्याः विशालकाया मूर्तिः पुरातत्त्वसम्बन्धीनि चित्राणि पर्यटकानाम् आकर्षणस्य केन्द्रम् इति शिक्षिका वदति। शिक्षिका अग्रे किं वदति इति अधुना पश्यामः। लद्दाखस्थितराजप्रासादस्य आन्तरिके भागे एको विशालः स्टोक् पैलेस्
संग्रहालयो वर्तते, यस्मिन् सप्तसप्ततिः कक्षाः सन्ति। अधुना शब्दार्थान् पश्यामः। लद्दाखस्थितराजप्रासादस्य लद्दाखे स्थितः इति लद्दाखस्थितः, तस्मिन् लद्दाखस्थिते राजप्रासादस्य इति लद्दाखस्थितराजप्रासादस्य। लद्दाखस्थितराजप्रासाद इति अकारान्त पुंलिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति। लद्दाखस्थितः अर्थात् लद्दाखे विद्यमानः इत्यर्थः। राजप्रासादस्य अर्थात् राजभवनस्य। आन्तरिके इत्यत्र आन्तरिक इति अकारान्तस्य पुंलिङ्गशब्दस्य सप्तमी विभक्तौ एकवचनान्तं रूपम् अस्ति। मध्यभागे इत्यर्थः। भागे इत्यत्र भाग इति अकारान्त पुंलिङ्गशब्दस्य सप्तमी विभक्तौ एकवचनान्तं रूपम् अस्ति। स्थाने इत्यर्थः। एकः इत्यत्र एक इति अकारान्त पुंलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। विशालः इत्यत्र विशाल इति अकारान्त पुंलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। दीर्घः इत्यर्थः। अत्र एकः विशालः इति पदद्वयं संग्रहालयः अस्य पदस्य विशेषणपदे स्तः। संग्रहालयः इति विशेष्यपदम् अस्ति। स्टॉक पैलेस इति संज्ञापदम् अस्ति। स्टॉक पैलेस इति स्थानविशेषस्य नाम अस्ति। संग्रहालयः इत्यत्र संग्रहालय इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। संरक्षणगृहं भण्डारगृहं वा इत्यर्थः। वर्तते इत्यत्र आत्मनेपदीयस्य वृत् धातोः लट् लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति। अस्ति इत्यर्थः। यस्मिन् इत्यत्र यद् इति दकारान्त सर्वनाम पुंलिङ्गशब्दस्य सप्तमी विभक्तौ एकवचनान्तं रूपम् अस्ति, तस्मिन् स्थाने इत्यर्थः। सप्तसप्ततिः इत्यत्र सप्तसप्तति इति इकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। सप्तसप्ततिः संख्याकाः इत्यर्थः। कक्षाः इत्यत्र कक्ष इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनान्तं रूपम् अस्ति। प्रकोष्ठाः इत्यर्थः। सन्ति इत्यत्र अस् धातोः लट् लकारस्य प्रथमपुरुषस्य बहुवचनान्तं रूपम् अस्ति। वर्तन्ते इत्यर्थः। सम्प्रति वाक्यस्य अवबोधनं कुर्मः। वर्तते अर्थात् अस्ति इति। कः वर्तते? संग्रहालयः वर्तते। संग्रहालयस्य नाम किं वर्तते? संग्रहालयस्य नाम स्टॉक पैलेस इति वर्तते। स्टॉक पैलेस इति कीदृशः संग्रहालयः वर्तते? स्टॉक पैलेस इति विशालः संग्रहालयः वर्तते। स्टॉक पैलेस इति विशालः संग्रहालयः कुत्र वर्तते? स्टॉक पैलेस इति विशालः संग्रहालयः लद्दाखस्थितराजप्रासादस्य आन्तरिके भागे वर्तते। लद्दाखस्थितस्य राजभवनस्य आन्तरिकभागे स्टॉक पैलेस नामके विशालसङ्ग्रहालये कति कक्षाः वर्तन्ते? लद्दाखस्थितस्य राजभवनस्य आन्तरिकभागे स्टॉक पैलेस नामके विशालसङ्ग्रहालये सप्तसप्ततिः कक्षाः वर्तन्ते। शिक्षिका अग्रे वदति यत् राजभवने एकः विशालः सङ्ग्रहालयः अस्ति, यस्य नाम स्टॉक पैलेस इति अस्ति। तस्मिन् सङ्ग्रहालये सप्तसप्ततिः प्रकोष्ठाः सन्ति। अग्रे कः किं पृच्छति अधुना पश्यामः। विशालः आचार्ये बौद्धानां सामाजिकजीवनं कीदृशम्? किं तेपि उत्सवप्रियाः? अधुना शब्दानाम् अर्थं पश्यामः। विशालः इत्यत्र विशाल इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। एकः बालकः। आचार्ये इत्यत्र आचार्या इति अकारान्तस्य स्त्रीलिङ्गशब्दस्य सम्बोधने प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। अत्र आचार्ये इति पदं
शिक्षिकायै प्रयुक्तम्। अतः सम्बोधने आचार्या इत्यस्य स्त्रीलिङ्ग शब्दस्य आचार्ये इति भवति। बौद्धानाम् इत्यत्र बौद्ध इति अकारान्तस्य पुंलिङ्ग शब्दस्य षष्ठी विभक्तौ बहुवचनम् अस्ति। बुद्धानुयायिनाम् इत्यर्थः। सामाजिक जीवनम् इत्यत्र सामाजिक जीवन इति अकारान्तस्य नपुंसकलिङ्ग शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। समाज जनानां जीवनम् इत्यर्थः। कीदृशम् इत्यत्र कीदृश इति अकारान्तस्य सार्वनामिक विशेषण शब्दस्य नपुंसकलिङ्गस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। अत्र कीदृशम् इति पदं सामाजिक जीवनम् इत्यस्य सार्वनामिक विशेषणपदम् अस्ति। सामाजिक जीवनम् इति पदं विशेष्यपदम् अस्ति। किम् इति अव्ययत्वेन प्रयोगः। तेपि ते अपि इति विच्छेदः। ते इत्यत्र तद् इति दकारान्तस्य सर्वनाम शब्दस्य पुंलिङ्ग शब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति, अर्थात् बौद्धजनाः। ते अपि इत्यत्र सन्धिनियमेन अ इत्यस्य स्थाने पूर्वरूप भवति। पूर्वरूपस्य अवग्रहचिह्नेन लेखनं भवति। अपि इति अव्ययपदम्। उत्सवप्रियाः इत्यत्र उत्सवप्रिय इति अकारान्तस्य पुंलिङ्ग शब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। पर्वप्रियाः इत्यर्थः। इदानीम् अवबोधनं कुर्मः। कः पृच्छति? विशालः पृच्छति। विशालः कां पृच्छति? विशालः शिक्षिकां पृच्छति। विशालः शिक्षिकां कस्मिन् विषये पृच्छति? विशालः शिक्षिकां सामाजिकजीवनविषये पृच्छति। विशालः शिक्षिकां केषां सामाजिकजीवनविषये पृच्छति? विशालः शिक्षिकां बौद्धानां सामाजिकजीवनविषये पृच्छति। विशालः शिक्षिकां बौद्धानां सामाजिकजीवनविषये किं पृच्छति? विशालः शिक्षिकां बौद्धानां सामाजिकजीवनविषये पृच्छति यत् किं बौद्धाः अपि उत्सवप्रियाः इति। विशालः शिक्षिकां पृच्छति यत् बौद्धानां सामाजिकजीवनं कीदृशम् अस्ति इति। किं बौद्धाः अपि उत्सवान् इच्छन्ति वा इति। शिक्षिका अग्रे किं वदति? अधुना पश्यामः। शिक्षिका: मानवः स्वभावाद् एव उत्सवप्रियः। अधुना शब्दानाम् अर्थं पश्यामः। शिक्षिका अर्थात् अध्यापिका। मानवः इत्यत्र मानव इति अकारान्तस्य पुंलिङ्ग शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। मनुष्यः इत्यर्थः। स्वभावात् इत्यत्र स्वभाव इति अकारान्तस्य पुंलिङ्ग शब्दस्य पञ्चमी विभक्तौ एकवचनान्तं रूपम् अस्ति। प्रकृतिवशात् इत्यर्थः। एव इति निश्चयार्थबोधकम् अव्ययपदम्। स्वभावात् एव अत्र सन्धेः कारणात् त स्थाने द अभवत्। उत्सवप्रियः इत्यत्र उत्सवप्रिय इति अकारान्तस्य पुंलिङ्ग शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। पर्वप्रेमी इत्यर्थः। अधुना अवबोधनं कुर्मः। कः उत्सवप्रियः अस्ति? मानवः उत्सवप्रियः अस्ति। मानवः स्वभावात् कीदृशः अस्ति? मानवः स्वभावात् उत्सवप्रियः अस्ति। शिक्षिका वदति यत् मानवः स्वाभाविकरूपेण उत्सवानां प्रेमी अस्ति। शिक्षिका पुनः वदति, बौद्धानां गम्पा नाम वार्षिकोत्सवः शीते आयाति। अधुना शब्दानाम् अर्थं पश्यामः। बौद्धानाम् इत्यत्र बौद्ध इति अकारान्तस्य पुंलिङ्ग शब्दस्य षष्ठी विभक्तौ बहुवचनान्तं रूपम् अस्ति। बौद्धजनानाम् इत्यर्थः। गम्पा इति संज्ञापदम् अस्ति। नाम इत्यत्र नामन् इति नकारान्तस्य नपुंसकलिङ्ग शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। वार्षिकोत्सवः इत्यत्र वार्षिक उत्सवः इति विच्छेदः।
वार्षिकोत्सवः अस्मिन् पदे गुणसन्धिः अस्ति। वार्षिकोत्सव इति अकारान्त पुंलिंग शब्दस्य प्रथमा विभक्तौ एकवचनम् अस्ति। प्रतिवर्षस्य उत्सवः इत्यर्थः। शीते इत्यत्र शीत इति अकारान्तस्य पुंलिंग शब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। शरद ऋतौ इत्यर्थः। आयाति इत्यत्र आं उपसर्गः या धातोः लट् लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति। आगच्छति इत्यर्थः। अधुना वाक्यस्य अवबोधनं कुर्मः। आयाति अर्थात् आगच्छति। कः आगच्छति? वार्षिकोत्सवः आगच्छति। वार्षिकोत्सवः कदा आगच्छति? वार्षिकोत्सवः शीते आगच्छति। केषां वार्षिकोत्सवः शीते आगच्छति? बौद्धानां वार्षिकोत्सवः शीते आगच्छति। बौद्धानां वार्षिकोत्सवस्य नाम किम् अस्ति? बौद्धानां वार्षिकोत्सवस्य नाम गम्पा इति अस्ति। शिक्षिका छात्रान् वदति यत् बौद्धाः उत्सवप्रियाः सन्ति। तेषां वार्षिकोत्सवस्य नाम गम्पा इति अस्ति। शिक्षिका अग्रे पुनः वदति, लामा यारु, फियांग, ताहथोक आदीनि ग्रीष्मपर्वाणि भगवन्तं बुद्धं प्रति भक्तिभावं दर्शयन्ति। अधुना शब्दानाम् अर्थं पश्यामः। लामा यारु, फियांग, ताहथोक एतानि त्रीणि संज्ञापदानि सन्ति। आदीनि इत्यत्र आदिन् इति नकारान्तस्य नपुंसकलिङ्ग शब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। ग्रीष्मपर्वाणि इत्यत्र ग्रीष्मपर्वन् इति नकारान्तस्य नपुंसकलिङ्ग शब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। ग्रीष्मकालिकाः उत्सवाः इत्यर्थः। भगवन्तम् इत्यत्र भगवत् इति तकारान्तस्य पुंलिङ्ग शब्दस्य द्वितीया विभक्तौ एकवचनान्तं रूपम् अस्ति। ईश्वरम् इत्यर्थः। बुद्धम् इत्यत्र बुद्ध इति अकारान्तस्य पुंलिङ्ग शब्दस्य द्वितीया विभक्तौ एकवचनान्तं रूपम् अस्ति। महात्मा बुद्धम् इत्यर्थः। अत्र भगवन्तम् इति पदं बुद्धम् इत्यस्य पदस्य विशेषणपदम् अस्ति। बुद्धम् इति पदं विशेष्यपदम् अस्ति। प्रति इति अव्ययपदम्। भक्तिभावम् इत्यत्र भक्तिभाव इति अकारान्तस्य पुंलिङ्ग शब्दस्य द्वितीया विभक्तौ एकवचनान्तं रूपम् अस्ति। श्रद्धायाः भावम् इत्यर्थः। दर्शयन्ति इत्यत्र दृश् धातोः णिच् प्रत्ययान्तस्य लट् लकारस्य प्रथमपुरुषस्य बहुवचनान्तं रूपम् अस्ति, अर्थात् प्रकटीकुर्वन्ति इति भावार्थः। इदानीम् अवबोधनं कुर्मः। दर्शयन्ति अर्थात् प्रदर्शनं कुर्वन्ति। किं दर्शयन्ति? भक्तिभावं दर्शयन्ति। कं प्रति भक्तिभावं दर्शयन्ति? भगवन्तं बुद्धं प्रति भक्तिभावं दर्शयन्ति। कानि भगवन्तं बुद्धं प्रति भक्तिभावं दर्शयन्ति? लामायारु, फियांग, ताहथोक आदीनि ग्रीष्मपर्वाणि भगवन्तं बुद्धं प्रति भक्तिभावं दर्शयन्ति। अग्रिमं वाक्यं पठामः। मठेषु उत्कीर्णा लेखा भित्तिलेखाश्च तिब्बतशैल्याः परिचायकाः। अधुना शब्दानाम् अर्थं पश्यामः। मठेषु इत्यत्र मठ इति अकारान्तस्य पुंलिङ्ग शब्दस्य सप्तमी विभक्तौ बहुवचनान्तं रूपम् अस्ति। आश्रमेषु इत्यर्थः। उत्कीर्णाः इत्यत्र उत्कीर्ण इति अकारान्तस्य पुंलिङ्ग शब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। उल्लिखिताः इत्यर्थः। लेखाः इत्यत्र लेख इति अकारान्तस्य पुंलिङ्ग शब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति, अर्थात् विवरणानि। भित्तिलेखाः इत्यत्र भित्तिलेख इति अकारान्तस्य पुंलिङ्ग शब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति, अर्थात् भित्तिलेख संकलनानि इति भावार्थः। च
इति अव्ययपदम्। तिब्बतशैल्याः इत्यत्र तिब्बतशैली इति ईकारान्तस्य स्त्रीलिङ्गशब्दस्य षष्ठी विभक्तौ बहुवचनान्तं रूपम् अस्ति। तिब्बतसंस्कृतेः इत्यर्थः परिचायकाः इत्यत्र परिचायक इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। बोधकाः इत्यर्थः। इदानीम् अवबोधनं कुर्मः। के लिखिताः सन्ति? लेखाः लिखिताः सन्ति। केषु लेखाः लिखिताः सन्ति? मठेषु लेखाः लिखिताः सन्ति। मठेषु अन्ये के लेखाः सन्ति? मठेषु अन्ये भित्तिलेखाः सन्ति। मठेषु लिखिताः लेखाः भित्तिलेखाः च कीदृशाः सन्ति? मठेषु लिखिताः लेखाः भित्तिलेखाः च उत्कीर्णाः सन्ति। मठेषु उत्कीर्णाः लेखाः भित्तिलेखाः च कस्याः शैल्याः बोधकाः सन्ति? मठेषु उत्कीर्णा लेखाः भित्तिलेखाः च तिब्बतशैल्याः बोधकाः सन्ति। मित्राणि, एतावता वयं पञ्चमपाठस्य तृतीयं भागं पठितवन्तः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।